शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचित्या वनस्पति क्षमया दर्धस्योजसा यत्ते अभ्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः प्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचित्या वनस्पति क्षमया दर्धस्योजसा यत्ते अग्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेष प्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचित्या वनस्पति क्षमया दर्धस्योजसा यत्ते अभ्रस्य विद्युतो दिवो वर्षन्ति वर्षयः एतदेष प्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचित्या वनस्पति क्षमया दर्धस्योजसा यत्ते अभ्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेष प्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचित्या वनस्पति क्षमया दर्धस्योजसा यत्ते अभ्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः अन्नाद्भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अद्यान्वचारिषं रसेना समगस्महि पयस्वानग्नादहि तमांसा सृजवर्चसा अन्नाद्भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अद्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमांसा सृजवर्चसा अन्नाद्भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञाद्भवति पर्जन्यो
अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामि ते मघ्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्व
विभृतो ये हविंषि ये श्रुत्या विभृतो ये मनुष्या हे अमृतं विभृतो ये हविंषि ये श्रुत्या विभृतो ये मनुष्या ध्यावत् पृथिवी भवतं ये श्रोणे ध्यावत् पृथिवी भवतं ये श्रोणे तेनो मुञ्चतमां वासाः नमस्तुत्याद्यावत् पृथिवीभ्यामन्तरिक्षं युध्यावे नमस्तुत्याद्यावत् पृथिवीभ्यामन्तरिक्षं युध्यावे हवींषि सूरीश्वरा हवींषि सूरीश्वरा भूमिमङ्गलं भूमिमङ्गलम् उदगमङ्गलं उदगमङ्गलम् अग्निमङ्गलं अग्निमङ्गलम् वायुमङ्गलं वायुमङ्गलम् गगनमङ्गलं गगनमङ्गलम् सूर्यमङ्गलं सूर्यमङ्गलम् चन्द्रमङ्गलं चन्द्रमङ्गलम् जीवमङ्गलं जीवमङ्गलम् जगतमङ्गलं जगतमङ्गलम् देहमङ्गलं देहमङ्गलम् मनोमङ्गलं मनोमङ्गलम् आत्ममङ्गलं आत्ममङ्गलम् भूमिमङ्गलं उदगमङ्गलं अग्निमङ्गलं वायुमङ्गलं गगनमङ्गलं सूर्यमङ्गलं चन्द्रमङ्गलं जीवमङ्गलं जगतमङ्गलं देहमङ्गलं मनोमङ्गलं आत्ममङ्गलं सर्वमङ्गलं भवतु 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 सर्वमङ्गलं भवतु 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 सर्वमङ्गलं भवतु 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 भूमिमङ्गलं भूमिमङ्गलम् उदगमङ्गलं उदगमङ्गलम् अग्निमङ्गलं अग्निमङ्गलम् वायुमङ्गलं वायुमङ्गलम् गगनमङ्गलं गगनमङ्गलम् सूर्यमङ्गलं सूर्यमङ्गलम् चन्द्रमङ्गलं चन्द्रमङ्गलम् जीवमङ्गलं जीवमङ्गलम् जगतमङ्गलं जगतमङ्गलम् देहमङ्गलं देहमङ्गलम् मनोमङ्गलं मनोमङ्गलम् आत्ममङ्गलं